किमत्रमेव उक्तवान् भवतः पिता शृण्वति चेत् अनन्तं भविष्यति। नमस्ते आचार्य। यस्य मरणं नास्ति सः एव देवः। मम पितुः मरणमेकं निश्चयेन भविष्यति, अतः सः देवः नास्ति। पुनः किमर्थं मम पितुः नाम जमदग्निः? नमस्ते महाराज, भवतः पुत्रः मम वाक्यं न शृणोति। प्रहलाद प्रहलाद अत्र आगच्छतु। वदतु हिरण्याय नमः। ॐ नारायणाय नमः। किमर्थं ये वदति? सः अस्माकं शत्रुः, अहमेव देवः। नारायण नारायण। कुत्र भवतः नारायणः? कुत्र अस्ति सः? कः सन्देहः? सर्वेपि अस्ति, स्तम्भेपि अस्ति। तर्हि पश्यामि, भवतः नारायणः अस्मिन् स्तम्भे अस्ति। प्रहलाद भवतः रक्षणात् नरसिंहः अवतारं स्वीकृतवान् अस्ति, तस्य समीपं गच्छतु। काक्षी 5 हिरण्यकशिपु वधं लक्ष्मीनरसिंह दर्शनं च नाट्यरूपेण पश्यामः। सिंहमुगने नरसिंहमुगने நெஞ்சிலே உன் புகழ் நாமத்தை சொல்லினான் போற்றுவேனே உன்னை
ரங்கநாதனையும் நரசிம்மரையும் கண்முன் நிறுத்தி நடிப்பால் எங்களை வியக்க வைத்த அன்பு சகோதர சகோதரிகளுக்கு நன்றி.